अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यो यज्ञः कर्मसमुद्भवः। अर्थात समस्ताः प्राणिनः जीवाः वा अन्नाद् उत्पन्नाः भवन्ति। अन्नस्य उत्पत्तिः मेघात् भवति। मेघस्य उत्पत्तिः यज्ञात् भवति। तथा च यज्ञः कर्मणः उत्पन्नः भवति। प्रिय छात्राः, अद्य वयं सप्तमकक्षायाः संस्कृतपाठ्यपुस्तकं दीपकं द्वितीयभागः इत्यस्य नवमपाठम् अन्नाद् भवन्ति भूतानि इति पठिष्यामः। एतस्मिन् पाठे संसारस्य उत्पत्तिविषये बोधितम् अस्ति। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। प्रसिद्धाम् एतां सूक्तिं वयं सर्वेपि श्रुतवन्तः एव स्युः। अस्य अर्थो विद्यते यत् अस्माकं भारतदेशस्य प्रतिष्ठा द्वाभ्यां कारणाभ्याम् अस्ति। तत्र प्रथमं कारणम् अस्ति भारतवर्षस्य प्राणभूता संस्कृतभाषा, यस्यां भारतदेशस्य सर्वमपि ज्ञानं, विज्ञानं, साहित्यं, कलादयश्च सन्निहिताः सन्ति। देशस्यास्य प्रतिष्ठाभूतं द्वितीयं महत्त्वभूतं कारणं वर्तते अस्माकं देशस्य चिरनवीना विशिष्टा च संस्कृतिः। एतयोः द्वयोः कारणेनैव अयं भारतदेशः निखिलेऽपि भूमण्डले अग्रणीः परिगण्यते। संस्कृतिस्तु संस्कृताश्रिता भवति इत्यत्र नास्ति कस्यचित् सन्देहः। अस्माकं प्राचीनाः ऋषिमुनयः, विद्वांसः, भाषाशास्त्रिणः, गणितज्ञः, खगोलविज्ञानिनः, भूगर्भशास्त्रज्ञाः, शिल्पकलाप्रवरः, सङ्गीतनाट्यकलाविशारदाः, तन्त्रज्ञाननिपुणाः, आयुर्वेदादिवैद्यशास्त्रधुरन्धराः, जलवायुप्रकृतिवातावरणज्ञाः, वास्तुस्थापत्यकलाप्रवराः, जीवशास्त्रस्य, रसायनशास्त्रस्य, लोहशास्त्रस्य च विज्ञातारः, राजनीतिज्ञः, अर्थशास्त्रज्ञाः, मनोविज्ञानिनः, तर्कनिष्णाताः, पाकशास्त्रविशेषज्ञाः, सौन्दर्यशास्त्रज्ञाः, नीतिशास्त्रनिपुणाः, विधिविधानपारङ्गताः, धर्मशास्त्रप्रवीणाः, सृष्टिविज्ञानज्ञाः, आचार्याः भारतवर्षस्य यशोध्वजां चतस्रीषु दिक्षु उत्तोलितवन्तः। अधुना अपि संस्कृतग्रन्थान् आश्रित्य अनेके जनाः, वैज्ञानिकाः वा शोधं कुर्वन्तः सन्ति। भारतीयदर्शनशास्त्रेषु सृष्टेः उत्पत्तिविषये नैके विचाराः प्रतिपादिताः सन्ति। एतादृशाः प्रमुखाः विचाराः वैदिकवाङ्मये, लौकिकवाङ्मये च विकीर्णाः वर्तन्ते। सृष्टिक्रमस्य विषये विद्यमानानाम् एतादृशानामेव विचाराणां चर्चां वयम्
अद्य एतस्मिन् सत्रे करिष्यामः। अधुना मातापुत्र्योः संवादमाध्यमेन सृष्टेः उत्पत्तिक्रमं वयं शृणुमः। पुत्री वदति, अम्ब, मम काचित् जिज्ञासा अस्ति। अर्थात, हे अम्ब, हे जननी, हे मातः, मम एका इच्छा अस्ति। वयं मनुष्याः, प्राणिनः, कीटाः च कथं भूलोके आगताः? प्राणिनः इत्युक्ते यस्य अन्तः प्राणाः सन्ति, जीवः अस्ति। कीटः इत्युक्ते कीटपतङ्गाः, मूषकः, पिपीलिका, तैलपः इत्यादयः। कथम् इत्युक्ते केन प्रकारेण? भूलोके इत्युक्ते पृथ्वीलोके, एतस्मिन् संसारे आगताः, आगतवन्तः, जन्म प्राप्तवन्तः। माता वदति, वत्से, हे पुत्री, हे बाले, तदर्थं भवती प्रथमं पृथिव्याः उत्पत्तिक्रमं जानीयात्। तदर्थम् इत्युक्ते वयं पूर्वं पठितवन्तः। इत्यस्य अर्थः भवति यत् मनुष्याः, प्राणिनः, कीटाः च कथं भूलोके आगताः इति ज्ञानार्थं। पुत्री वदति, अहो, रोचकं स्यात्, एतत् कृपया श्रावयतु अम्ब। रोचकम् इत्युक्ते रुचिपूर्णम्, आनन्ददायकं। श्रावयतु इत्युक्ते वदतु, वदतु अम्ब। माता वदति, अस्तु। प्रथमं ब्रह्मणः आकाशस्य उत्पत्तिः अभवत्। ब्रह्मणः इत्युक्ते ब्रह्मदेवात्। पुत्री वदति, ब्रह्म इत्युक्ते किम् अम्ब? माता वदति, ब्रह्म इत्युक्ते चेतनाशक्तिः, ऊर्जा वा, या सर्वत्र व्याप्ता अस्ति। यथा आकाशः अणुः च सर्वत्र व्याप्तः अस्ति। व्याप्तः इत्युक्ते विद्यमानः अस्ति, उपस्थितः अस्ति। यस्य सर्वत्र सर्वदा उपस्थितिः भवति। पुत्री वदति, अनन्तरं? माता वदति, आकाशात् वायोः उत्पन्नः। पुत्री वदति, पृथिवी कदा उत्पन्ना? माता वदति, शृणोतु, वदामि। वायोः अग्निः उत्पन्नः। वायुः इत्युक्ते वायुतः। पुत्री वदति, एतत् सर्वं किमर्थम् अम्ब? साक्षात् मनुष्याणाम् उत्पत्तिं वदतु। माता वदति, अयि वत्से, एतत् सर्वं नास्ति चेत् कथं मनुष्याः, प्राणिनः वा जीवन्ति? अर्थात, यदि वायुः न भवति, अग्निः न भवति, पृथिवी न भवति, आकाशः अपि न भवति, तर्हि मनुष्याः, प्राणिनः वा कथं जीवन्ति? पुत्री वदति, जलम्, आहारः, वायुः च अस्ति चेत् पर्याप्तं खलु? माता वदति, आम्, अतः तेषामपि उत्पत्तिं जानातु। पुत्री वदति, तर्हि अग्नेः कस्य उत्पत्तिः अभवत्? माता वदति, अग्नेः जलस्य उत्पत्तिः अभवत्। पुत्री वदति, जलात् मनुष्यस्य उत्पत्तिः खलु? माता वदति, नैव वत्से, जलात् पृथिव्याः उत्पत्तिः अभवत्। पुत्री वदति, अहो, सत्यम्, अहं विस्मृतवती एव।
पृथिव्याः तु प्राणिनः मनुष्याः च उत्पन्नः। माता वदति, नहि नहि, पृथिव्याः औषधीनां सस्यानां वृक्षादीनां च उत्पत्तिः अभवत्। पुत्री वदति, अहो अद्भुतम्। माता वदति, सस्येभ्यः आहारस्य उत्पत्तिः अभवत्। पुत्री वदति, आम्, आहारस्य उत्पत्तेः परं भूमौ सर्वमपि आगतमेव। आहारात् कीटाः, प्राणिनः, मनुष्याः उत्पन्नाः खलु अम्ब। माता वदति, अहो, मम पुत्री बहु चतुरा अस्ति। सत्यम् उक्तवती भवती। चतुरा इत्युक्ते बुद्धिमती। पुत्री वदति, अम्ब, भवती एतत् सर्वं कथं जानाति? माता वदति, अहम् आधुनिकं रसायनशास्त्रम् उपनिषद् ग्रन्थान् च पठितवती। पुत्री वदति, अहो, अहमपि उपनिषदं पठामि अम्ब। माता वदति, सत्यं वत्से, उपनिषद् ग्रन्थाः अवश्यमेव पठनीयाः, यतः अस्माकं भारतस्य मौलिकं ज्ञानं तेषु निहितम् अस्ति। तेन अस्माकं जीवनस्य अपि उत्कर्षः भवति। अस्तु छात्राः, मम विश्वासः अस्ति यत् एतस्यां चर्चायां भवन्तः निश्चयेनैव सृष्टेः उत्पत्तिविषयकं किमपि नवीनं रुचिकरं च ज्ञानं प्राप्तवन्तः स्युः। पुनश्च इयं चर्चा भवतां भाविजीवने अध्ययने च सहायिका लाभकरी च स्यादेव इत्यपि निश्चप्रचं वक्तुं शक्यते। भवन्तः अद्य प्राप्तस्य ज्ञानस्य विस्तारं स्वाध्यायेन अन्यैः शिक्षकैः, कुटुम्बजनैः, मित्रैः च सह चर्चया करिष्यन्ति इत्यपि अहम् आशासे। भवन्तः स्वाध्यायवन्तः, परिश्रमिणश्च भवन्तु इत्येतेन शुभकामनावाक्येन सहैव अहम् अद्याधुना स्ववाचा अत्रैव विरमामि। धन्यवादः। नमो नमः। जयतात् संस्कृतवाणी, जयतात् भारत संस्कृतिः।